श्रीमद् वाल्मीकिरामायणं किष्किन्धाकाण्डं पञ्चदशः सर्गः। सुग्रीवनिनादश्रवणेन रोषाद्युद्धयोत्पततो वालिनस्तत् पत्न्या तारया हेतूपन्यासपुरस्सरं प्रतिषेघः। अथ तस्य निनादं तं सुग्रीवस्य महात्मनः शुश्रावान्तः पुरगतो वाली भ्रातुरमर्शनः। श्रुत्वा तु तस्य निनदं सर्वभूतप्रकम्पनं मदश्वचैकपदे नष्टः क्रोधश्चापादितो महान्। ततो रोषपरीताङ्गो वाली स कनकप्रभः उपरक्त इवादित्यः सद्यो निष्प्रभतां गतः। वाली दंष्ट्राकरालस्तु क्रोधादीप्ताग्नि लोचनः। भात्युत्पति पतितपद्माभः समृणाल इव हृदः। शब्दं दुर्मर्शनं श्रुत्वा निष्पपात ततो हरिः वेगेन च पदन्यासै धारयन्निव मेदिनीं। तं तु तारा परिष्वज्य स्नेहाद्दर्शितसौहृदा उवाचत्रं त्रस्तसम्भ्रान्ता हितोदर्कमिदं वचः। साधु क्रोधमिमं वीर तदीवेगमिवागतं शयनादुत्थितस्काल्यं त्यज भक्तामिव स्रजम्। काल्यमेतेन सङ्ग्रामं करिष्यसि च वानर वीरते शत्रुबाहुल्यम् फल्गुता वा न विद्यते सहसा तव निष्क्रामो मम तावन्न रोचते। श्रूयतामभिधास्यामि यन्निमित्तं निवार्यते पूर्वमापतितक्रोधात् स त्वामाह्वयते युधि। निष्पत्य च निरस्तस्ते हन्यमानो दिशो गतः त्वया तस्य निरस्तस्य पीडितस्य विशेषतः। इहैत्य पुनराह्वानं शङ्कां जनयतीव मे दर्पश्च व्यवसायश्च यादृशस्तस्य दर्दतः। निनादस्य च संरम्भो नैतलम्बं लम्बं नैतदल्पं हि कारणं नासहायमहं मन्ये सुग्रीवं तमिहाद्गतम्। अवष्टब्ध सहायश्च यमाश्रित्यैष गर्जति प्रकृत्या निपुणश्चैव बुद्धिमान्शैव वानरः। नापरीक्षितवीर्येण सुग्रीवसङ्ख्ययेष्यति पूर्वमेव मया वीर श्रुतं कथयो वचः। अङ्गदस्य कुमारस्य वक्ष्याम यद्य हितं वचः। अङ्गदस्तु कुमारोऽयं वनान्तमुपर् निर्गतः प्रवृत्तिस्तेन कथिता चारैरासीन्निवेदिता। अयोध्याधिपतेः पुत्रौ शूरौ समरदुर्जयौ इक्ष्वाकूनां कुले जातौ प्रस्थितौ रामलक्ष्मणौ। सुग्रीवप्रियकामातं प्राप्तौ तत्र दशरथ दुरासदौ। स ते भ्रातुर्हि विख्यातः सहायो रणकर्मणि रामः परबलामदीं युगान्ताग्निरिवोत्थितः। निवासवृक्षसाधूनाम् आपन्नानां परागतिः आर्तानां संशयश्चैव यशसैश्चैकभाजनं ज्ञानविज्ञानसम्पन्नो निदेशो निरतः पितुः। धातूनामिव शैलेन्द्रो गुणानामाकरो महान् तत्क्षमो न विरोधस्ते सहतेन महात्मना। दुर्जयेन प्रमेयेण रामेण रणकर्मसु शूरवक्ष्यामि ते किञ्चिन् न चेच्छाम्यभ्य सूयितुं श्रूयतां क्रियता चैव तव वक्ष्यामि यद्दितम्। यौवराजेन सुग्रीवं तूर्णं
साध्वभिषेच्छय विग्रहम् माकृता वीर भ्रात्रा राजय वीयस अहं हिते क्षमं मन्ये तेन रामेण सौहृदम् सुग्रीवेण च सम्प्रीतिं वैरमुत्सृज्य दूरतः लालनीयो हि ते भ्राता यवीयानेश वानरः तत्र वा सन्निहस्थो वा सर्वथा बन्धुरेव ते न हि तेन समं बन्धुं भुवि पश्यामि कञ्चन दानमानादिसत्कारैः कुरुष्व प्रत्यनन्तरं वैरमेतत् समुत्सृज्य तव पार्श्वे सतिष्ठतु सुग्रीवो विपुलग्रीवो महाबन्धुर्मतस्तव भ्रातृ सौहृदमालम्ब्य नान्या गतिरिहास्ति ते यदि ते मत्प्रियं कार्यं यदि चावैषि मां हितां यथा च यदि चावैषि मां हितां याज्यमानः प्रियन्ते प्रियत्वेन साधुवाक्यं कुरुष्व मे प्रसीदपत्यं शृणु जल्पितं हि मे न रोषमेवानुविधातुमर्हसि क्षमोहिते कोशरज राजसूनुना न विग्रहक्षक्रमसमानतेजसा तदा हि ताराहितमेव वाक्यं तं वालिनम् अपत्यमिदं बभाषे न रोचते तद्वचनं हि तस्य कालाभिपन्नस्य विनाशकाले इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे पञ्चदशः सर्गः।